चंद्रबाबु नायडू नाम धर्मपुत्रोद्भवस्य चंद्रबाबु नाम राजनामधेयस्य आयुरारोग्यश्वर्या भूत्यब्र सीमा श्रीमान काश्यपसगोत्रः रघुरामकृष्णराज नामधेयः सर्वथा धर्मपुत्रोद्भवस्य काश्यपसगोत्रोद्भवस्य रघुरामकृष्णराज वर्मा नामधेयस्य आयुरारोग्यश्वर्या भूत्यर्थम् अस्मिन् ग्रामे स्थितानां ब्राह्मणानां चातुर्वर्णानां तदितरवर्णानां गावोत्सरक्षप्रविदक्षेरप्रदानेन अस्मिन् ग्रामे अस्मिन् मण्डले अस्मिन् नियोजकवर्गाणाम् अस्मिन् देशे अस्मिन् राष्ट्रे विशेषतः इमानस्या सकल ब्रह्मक्षत्रिवैश्यशुद्ध दलिका जनानां वर्तकजनानां वृत्तिजनानां सर्वविधजनानाम् ओम अनुकूलिताभिमानधानि प्राप्तिपूर्वकां श्री परदेवता संपूर्ण प्रसासिद्ध्यर्थम् श्री परदेवता संपूर्ण प्रसासिद्ध्यर्थम् श्री महाकाली महालक्ष्मी महासरस्वती देवता स्वरूपिणी श्री त्रिशक्ति स्वरूपिणी श्री महाकामेश्वरासी महाकामेश्वर्यंभा श्री महाश्री चक्रनगर सम्राज्ञी श्री महाराजराजेश्वरी प्रतापवर्धि अखंड देवी ब्रह्मा सिद्धि द्वारा इमान्याः दिग्विजयाभिवृद्ध्यर्थम् महाहुतिं समर्पयामि। जय जय हे जगदंबे भक्तवत्सले परात्परे परम पावने ఒకసారి అందరూ వచ్చి స్పర్శించేసి అనుకుంటారు విశ్వదేన హృదయేన ఇష్టరాజాదిస్యే వజ్రేణ శరశ్చందే శాంతాస్తు శివాదిశ విశ్వద పరిభాంతు సర్వదిశ్యాంతి శాంతి శాంతి ओम विसंग वृष्टि मुम्रणा पिशाचिमिंद्र संवृण सर्वं रक्षोरिवरुह्या ओम सहनावतु सर्वो भुनक्तो साधीर्यं करावहे यजस्विनावदीतमस्तमाविद्विषावहे ओम शांति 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 ओम सहनावतु सहनो भुनक्तो साधीर्यं करावहे यजस्विनावदीतमस्तमाविद्विषावहे ओम शांति शांति शांति